अथ षोडशोऽध्यायः। वृषराशेः रोहिणी नक्षत्रस्य प्रथमचरणम्। शिव उवाच अथाथ सम्प्रवक्ष्यामि ब्रह्मनक्षत्रजं फलम्। रोहिण्याः प्रथमे पादे यस्य जन्म च जायते तस्य कर्म पुरो देवी सञ्चितं सम्ब्रवीम्यहम्। अन्तर्वेद्यां द्विजः कश्चित् गोपनामो वसत्प्रिये पुण्यकर्मविहीनश्च चौरकर्मरतः सदा। सार्धं चौरेण भो देवी बहुद्रव्यमुपार्जितम्। परस्त्रीलम्पटो देवी स्वभार्यां परिमुच्य च। एवं बहुगते काले कालवश्यस्ततोऽभवत्। यमाज्ञया यमदूतैः नरके नाम कर्दमे वासयामास भो देवी 60 वर्षसहस्रकम्। नरकान्निःसृतो देवी कुक्कुटत्वं प्रजायते। ततो यातो महादेवी नरयोनिं च दुर्लभम्। पाण्डुरोगेण संयुक्तः पुत्रो नैव प्रजायते। वैश्याः कन्याः प्रजायन्ते पुत्रस्य मरणं भवेत्। तस्योपदानं वक्ष्यामि तत्सर्वं शृणु मे प्रिये। श्रीं नमः शिवाय मन्त्रेण लक्षजाप्यं च कारयेत्। पार्थिवं तिलपिष्टेन गोमयेन तथा प्रिये। पूजयामास विधिवत् भक्तियुक्तेन चेतसा। होमं वै कारये देवी षडंशं दक्षिणां ततः। आचार्याय सुवर्णं च पूर्वपापविशुद्धये। कूपं खात्वा ततो देवी वाटिकां चैव कारयेत्। एवं कृतेन सन्देहो रोगनाशो भवेदनो। कन्यका न भवेत् देवी पुत्रश्चैव प्रजायते। मृतवत्सा लभेत् पुत्रं चिरञ्जीविनमुत्तमम्। इति षोडशोऽध्यायः।